नमो भगवते वासुदेवाय। दशमस्कंद अथ चतुरशीतितमोऽध्यायः। श्रीशुक उवाच। श्रुत्वा पृथा सुबलपुत्रथयाज्ञसेनी माधव्यथ क्षितिपपत्य उत सगोप्यः कृष्णेऽखिलात्मनि हरौ प्रणयानुबन्धम् सर्वाभिशस्यरलमाश्रुकलाकुलाक्षः इति सम्भाषमाणासु स्त्रीभिः नृभिर्नृषु आयुयुमनयस्तत्र कृष्णरामादिदृक्षया दैपायनो नारदश्च च्यवनो देवलोसितः विश्वामित्रः सथानन्दो भारद्वाजोऽथ गौतमा रामः सशिष्यो भगवान् वसिष्ठो गालवो भृगु पुलस्त्यः कश्यपोत्रिश्च मार्कण्डेयो बृहस्पतिः द्वितः श्रीतः चैकतश्च ब्रह्मपुत्रास्तथाङ्गिरः अगस्त्यो याज्ञवल्क्यश्च वामदेवादयो परे तान् दृष्ट्वा सहसोत्थाय प्रागासीना नृपादयः पाण्डवः कृष्णरामौ च प्रणेमोर्विश्ववन्दितान् तानानर्चुर्यथा सर्वे सह रामोच्युतोर्चयत् स्वागतासनपादार्घ्य मल्यधूपानुलेपनैः उवाच सुखमासीनान् भगवान् धर्मगुप्तनुः सदस्तस्य तस्य महतो यत वाचोऽनुसृण्मतः। श्रीभगवानुवाच। अहो वयं जन्मभृतो लब्धं कात्स्रेण तत्फलं देवानामपि दुष्प्रापं यद्योगेश्वरदर्शनं किं स्वल्पतपसां नृणाम् अर्चायां देवचक्षुषां दर्शनस्पर्शप्रश्नप्रैः पादार्चनादिकम् न याम्ययानि तीर्थानि न देवा मृक्षलामयः ते पुनन्त्युरुकालेन दर्शनादेव साधवः नाग्निर्न सूर्यो न च चन्द्रतारका न भूर्जलं खसनोऽथ वाङ्मनः उपासिता भेदकृतो हरन्त्यघं विपश्चितो घन्ति मुहूर्तसेवया यस्यात्मबुद्धिः कुणपेत्रधातुके स्वधिकलत्रादिषु भौमैज्यदिः यतीर्थबुद्धिसलिलेन कर्हिचिन् जनेषु विज्ञेषु स एव गोखरः। श्रीशुक उवाच। निशम्मित्थं भगवतः कृष्णस्य कुण्ठमेधसः वचो दुरन्वयं विप्रा तूष्णीमासन् भ्रमध्य चिरं विमृश्य मुनय ईश्वरस्येषितव्यतां जनसंग्रह इत्युचु स्मयन्तस्तं जगद्गुरुं मुनय उजुः यन्मायया त्वत्त्वविदुत्तमा वयं विमोहिता विश्वसृजा मधीश्वरः यदीशितव्यायति गूढ इहया अहो विचित्रं भगवद् विचेष्टितम् अनीह एतद् बहुधैकात्मना सृजत्यवत्यतिनवध्यते यथा भूमिर्हि भूमिर्बहुनाम रूपिणी अहो विभुम्नं सरितं विडम्बनम् अथापि काले स्वजनाभिगुप्तैः बिभर्षि सत्वं खलनिग्रहाय च स्वलीलया वेदपथं सनातनं वर्णाश्रमात्मा पुरुष परो भवान् ब्रह्मते हृदयं शुक्लं तपस्वाध्याय संयमै यत्रोपलब्धं सद्व्यक्तम् अव्यक्तं च ततः परं तस्माद् ब्रह्मकुलं ब्रह्मन् शास्त्रयोनिस्त्वमात्मनः सवाजयसि श्रद्धाम तद्ब्रह्मण्याग्रणिर्भवान् अद्य नो जन्म साफल्यं विद्याया तपसोदृशः त्वयात्सङ्गम्य सत्सङ्गत्या यदन्तः श्रेयसां परः नमस्तस्मै भगवते कृष्णाय कुण्ठमेधसे स्वयोगमाययाच्छन्न महिम्ने परमात्मने नम्यं विन्द्यन्तमी भूपा एकरामाश्च वृष्णयः मायाजवनिकाच्छन्नम् आत्मानं कालमीश्वरं यथा शयानः पुरुषः आत्मानं गुणतत्त्वदृग् नाम मातेन्द्रियाभातं न वेदरहितं परम् एवं त्वं नाम मात्रेषु विषयेष्विन्द्रियदेहया मायया विभ्रमचित्तो न वेद स्मृत्युमप्लवात् तस्याद्यते ददृश माङ्घ्रिमोगमर्ष तीर्थास्पदं हृदि कृतं सुविपकयोगैः उत्सिक्तभक्त्युपहता सयजीवकोशा
आपुर्भव गतिमथो नुगृणान् भक्तान्। श्रीशुक उवाच इत्यनुज्ञाप्य दासार्हं धृतराष्ट्रं युधिष्ठिरं राजर्षि स्वाश्रमान् गन्तुं मुनयो ददिरे मनः। तद्वीक्ष्य तानुपव्रज्य वासुदेवो महायशः प्रणम्य चोपसंगृह्य बभासेदं सुयंत्रितः। वसुदेव उवाच नमो वः सर्वदेवेभ्य ऋषय श्रोतुमर्हथ कर्मणा कर्म निर्हारो यथा स्यान् तददत अच्युताम्। नारद उवाच नाति चित्रमिदं विप्रा वसुदेवो बुभुत्सया कृष्णं मत्वार्भकं यन्न पृच्छति स्त्रियात्मनः। सन्निकर्षो हि मर्त्यानां नादरणनतकारणं गाङ्गं हित्वा यथान्नाम्भस्तत्रत्यो याति शुद्धये यस्यानुभूतिकालेन लयोत्पत्त्यादिनास्य वै स्वतोऽन्यस्माच्च गुणतो न कुतश्च नरिष्यति। तं क्लेशकर्म परिपाकगुणप्रवाहैरव्याहतानुभवमीश्वरमद्वितीयं प्राणादिभिः स्वविभवैरुपगूढमन्यो मन्येत सूर्यमिव मेघमिहो परागैः। अथोर्चो मुनयो राजन् भास्यानानकदुन्दुभिं सर्वेषां शृणुतां राज्ञं तथैवाच्युतरामयोः। कर्मणा कर्म निर्हार एष साधु निरूपितः यत्श्रद्धया यजते विष्णुं सर्वयज्ञेश्वरं मखैः। चित्तस्योपशमोऽयं वै कविभिः शास्त्रचक्षुषा दर्शितः सुगमो योगो धर्मश्चात्ममुदावह। अयं स्वस्थयनः पन्थाधिजातेर्गृहमेधिनः यत्श्रद्धयात्मवित्तेन शुक्ले निज्जेत पुरुषः। वित्तैषणां यज्ञदाने गृहे दारसुतैषणाम् आत्मालोकैषणां देव कालेन वृषजद्बुधः। ग्रामे त्यक्तैषणा सर्वे ययुर्धीरास्तपोवनं ऋणस्त्रिभिर्द्विजो जातो देवर्षि पितॄणां प्रभो। यज्ञा अद्यन पुत्रास्तान् निस्त्र्य न सत्यत्यजन् पतेद् त्वं तद्य मुक्तोदाभ्यां वैऋषिर्पित्रोर्महामते। यज्ञै देवर्णमुन्मुच्य त्रिनिर्णो शरणो भवः। वसुदेव हवान्नूनं भक्त्या परमया हरिं जगतामीश्वरं प्रार्चः स यद्वा पुत्रतां गतः। श्रीशुक उवाच इति तद्वचनं श्रुत्वा वसुदेवो महामनः तान् ऋषीन् बभ्रे मूर्धान्नम्य प्रसाद्य च। तैनं ऋषयो राजन् वृता धर्मेण धार्मिकं तस्मिन् न जाय जयन् क्षेत्रे मखैरुत्तमकल्पकैः। तदीक्षायां प्रवृत्तायां वृष्णयः पुष्करस्रजः स्नातः सुवाससो राजन् राजानः सुष्ठुलङ्कृतः। तन्महिष्यश्च मुदिता निष्कण्ठ्यः सुवाससः दीक्षाशाला मुपाजग्मुरावलिप्ता वस्तुपाणयः। नीदु मृदङ्गपणः पणव शङ्खभिर्या नकादयः नरतुर्नटनर्तक्य तुष्टुभुः सुतमागतः। जगुषु कण्ठयो गन्धर्व सङ्गीतं सह भर्तृकः तमभ्यसिञ्चन् विधिवद् मव्यक्तमतऋत्विजः पत्नीभिरष्टदशभिः सोमराजमिवोढुभिः। ताभिर्दुकूलबलवै हारनूपुरकुण्डलैः स्वलङ्कृताभिर्विभवौ दीक्षितो जिनसंवृतः। तस्यर्त्विजो महाराज रत्नकौशेयवाससः सदसस्याभिरेजेस्ते यथा वृत्रणहणोध्वरे। तदा रामश्च कृष्णश्च स्वैर्बन्धुभिरन्वितौ रीजतुः स्वसुतैर्दारैर्जीवेशौ स्वविभूतिभिः। यजेनुयज्ञं विधिना अग्निहोत्रादिलक्षणैः प्रकृते विकृतैर्यज्ञैर्द्रव्यज्ञानक्रियेश्वरम्। अर्थत्रिभ्यो ददाद काले यथा मातं सदक्षिणः स्वलङ्कृतेभ्यो लङ्कृत्य गोभूकन्या महाधनः। पत्नी संजा जवावृथि चरित्वाति महर्षय सस्नुः रामहृदे विप्रा यजमान पुरस्सरः। स्नातोऽलङ्कारवासांसि वन्दित्योभ्य दातथा स्त्रिय ततः सलङ्कृतो वर्णां नासभ्यो नेन पूजयेत्।
वन्दुन् सदारान् ससुतान् पारिबर्हेण भूयसा विदर्भकुशल कुरुन् काशीकेकेयसृञ्जयान् सदस्वत्रिगसुरगणान् नृभूतपितृचारणं श्रीनिकेतमनुज्ञाप्य ससन्तः प्रयोगक्रतुं धृतराष्ट्रोऽर्जुन पार्थ भीष्मो पृथायमो नारदो भगवान् व्यास सुहृद् बान्धवाः वन्धुन् परिष्वज्य यदुन् सौहृदाद् क्लिन्नचेतस ययो वीरः कृष्णेन स्वदेशां स परेज्जनः नन्दस्तु सह गोपालैर्बृहत्या पूजयार्चितः कृष्णरामोग्रसेनाद्यैर्निवासिद् बन्धुवत्सलः वसुदेवञ्जसोतिर्यः मनोरथ महार्णवं सुहृद्प्रीतमना नन्दमाह करे स्पृशन् वसुदेव उवाच भ्रातरीसकृतपाशो नृणां स्नेहसङ्गितः तं दुस्त्यजमहं मन्ये सुराणामपि योगिनाम् अस्मास्त्वप्रतिकल्पेयं यत्कृताज्ञेषु सत्तमहि मैत्यार्पिता फला वापि न निवर्तित कर्हिचित् प्रागकल्पाच्च कुशलं भ्रातर्वो न चरामहि अधुना श्रीमदान्धाक्ष न पश्याम पुरः सतः मां राज्य श्रीरभूदुपुंस श्रेयकामस्य मानद स्वजनानुत बन्धुन् वा न पश्यति यथान्ददृग् श्रीशुक उवाच एवं सौहृददशै स्थिल्यः चित्त आनकदुन्दुभिः रुरोधः तत्कृतां मैत्रीं स्मरन्नश्रुविलोचनः नन्दस्तु सख्युप्रियकृत् प्रेम्णा गोविन्दरामयोः अद्य स्व इति मा शास्त्रीन् यदुर्भिर्नानितो वसत् ततः कामै पूर्णमाणः सव्रजः सह बान्धवः पारार्ध्यभरणं क्षोम नानार्घ्य परीक्षदैः वसुदेवोग्रसेनाभ्यां कृष्णोद्धवबलादिभिः दत्तमादाय पारिबर्हं यापितो यदुभिर्ययौ नन्दो गोपाश्च गोप्यश्च गोविन्द चरणाम्बुजे मनाक्षिप्तं पुनः हर्तोर्मनिषा मथुरां ययुः वन्दुषु प्रतियातेषु वृष्णयः कृष्णदेवता भिक्ष प्रावृशमासन्ना ययोर्द्वारवतीं पुनः जनेभ्य कथयाञ्चक्रुर् यदु देवमहोत्सवं यदासी तीर्थयात्रायां सुहृद् सन्दर्शनादिकं स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे तीर्थयात्रा अनुवर्णनं नाम चतुरशीतमोऽध्याय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः।